अवचोर्धाता आदो अवाधराता आदो सर्वतो मां बायि बायि समन्तात् तं हाङ्मये मया तं सच्चिदानन्दाद्वितीयोऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं ओं नमो व्रातपदये नमो घनपदये नमः प्रमदपदये नमस्ते स्लम्बोदराय एक ओं नमो व्रातपदये पैनवैन नमो व्रातपदये नमो घनपदये नमः प्रमदपदये कश्चैकदन्तश्च कपिलो गजकन्निकः लम्बोदरश्च विकटो विघ्नराजुगणाधिपः धूम्रकेतुर्घनाध्यक्षो पालम्बोदरश्च विकटो विघ्नराजुगणाधिपः धूम्रकेतुर्घनाध्यक्षो पालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णकाकृत्प्रण आयुगुंशदारिदो दधिना स्नापयामि शुक्रमसे ज्योतिरसे तेजोसे देवो वः माया महास्ते दक्षिणेन विद्महित्वा त्वगोर्मन्दुवेष्टं त्ववेमगो त्ववेमात् आपलनेर्या आपला पुष्प्या च पुष्पिनीः बृहस्पते प्रसुतास्तानो मञ्च विश्वदक्ष्म्या मृभजा नमस्ते सधायाना तदा दृष्टवे उभाभ्यामुदे नमो बाहुभ्यां तवदनस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगादिवेशयो षण्णास्पदवदे दक्षयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञवधे देवे स्वस्तिरस्तु नः ओं सुमुखश्चैकदन्तश्च कपिलो गजकन्निकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः सुङ्ग्रमाया महास्ते दक्षिणेन विद्महित्वा त्वविकुर्मन् त्ववेदेष्टुं त्ववेमगो त्ववेमं गन्धद्वारान्तरादर्शा नित्यभिष्टाङ्गरेशिनी ईश्वरेकं सर्वभूतानां तामेदादो त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्ष्यमामृतादो सिद्धिप्रदायकाय नमः ओं सुमुखाय नमः एकदन्ताय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः ओं हिरण्याभात्रं पूर्णं ददाते मदियो स्थाने देहे कदा ఏం చెప్తావు చెప్పండి భలే కల వచ్చింది స్వామి ఓం అగ్నిం ధోతం వృణీమహే భూతారం విశ్వవేదసో అస్య యజ్ఞ సుకృతం అగ్నిదేవాయ महागणपतिं नमः ओं घनानां गणपतिं अवामहे कविं कवीनामुपमष्टवस्तमो नमो व्रातपतये नमो घनपतये नमः प्रमदपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्नविनाशे ओं श्रीं क्लीं घं घं गणपतये वरवरद सर्वजनं मे वशमानः स्वाहा ओं श्रीं